ओम नमो भगवते वासुदेवाय। स्वस्ति श्रीगणेशाय नमः। श्री सरस्वते नमः। श्री गुरुचरणकमलेभ्यो नमः। श्रीमद्हंससमारभ्यां सनकादिकमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परां। नमस्मदाचार्यपरम्पराभ्यो नमो नमो भगवता व्रजेभ्यो नमो नमो नन्तमुखमरेभ्यो नमः। श्री श्रीपतये नमस्तु श्राद्धा श्रार्पणमस्तु। श्राद्धे गोविन्द गोपाल। राधे राधे सम्पूर्णमा राधे राधे छ। आज बल्ल हाम्रो दसैँ आएको छ। अस्ति अस्ति सुतक परेर टिका लाउन पनि पाइएन। हाम्रो सत्सङ्गमा पनि बिचमा त्रुटि भयो र आज धेरै गर्दिनँ, अर्थ गर्न पनि भ्याउँदिनँ। त्यही भएर अन्तिमका 2टा अध्याय मात्रै पाठ गरेर सुनाउँछु र त्यसपछि टिका लगाउन जानु छ। अन्त पनि काम छ है। राधे राधे। पहिला पाठ श्रवण गरौँ है। 2 अध्याय 12 स्कन्दको 2टा 12 र 13 अध्याय। यो चाहिँ नित्य पाठ गर्नुपर्छ। अथ द्वादशो पुष्पकः सुतोवाच नमो धर्माय महते नमः कृष्णाय वेदसे ब्रह्मण्येव नमस्कृत धरान् भक्ते सनातनान् एतद्वा कथं विप्रा विष्णुचरितम् अद्भुतं भवद्भिर्यदहं पृष्ठो नारायणं प्रशंसितम् अत्र संकीर्तितः साक्षात् सर्वपापो हरो हरिनारायण ऋषिकेश भगवान् सततां पतिः अत्र ब्रह्म परं गुह्यं जगतः प्रभवाप्ययं ज्ञानं च तदुपाख्यानं प्रोक्तं विज्ञानसंयुक्तं भक्तियोगसमाख्यातो वैराग्यं च तदाश्रयं परिचितमुपाख्यानं नारदाख्यानमेव च प्रायपवेशराजस्य परिचितः शुकस्य ब्रह्मसभस्य संवादस्य परिचितः योगधारणयोत्क्रान्तिः संवादो नारदाजयोः अवतारानुगीतं च सर्गः प्राधान्यतोऽग्रतः विदुरोधवः संवादः च त्रिमैत्रेयोस्ततः पुराणसंहिता प्रश्नो महापुरुष संस्थितिः ततः प्राकृतिकः सर्गः सप्तवैकृतिकः च ये ततो ब्रह्मण्य सामोदेवराजपुरुषेत कालस्य स्थूलसूक्ष्मस्य गतिपद्मसमुद्भव भुव उदाहरणं बोधैर्हिरण्यक्ष बोधयथा ऊर्ध्वत्रियगवाक् सर्गो रुद्र सर्ग तथैव च अर्धनारी नरस्यात यतः स्वयंभवो मनो शतरूपस्य स्त्रीणामाद्यं प्रकृतिरुत्तमा सन्तानधर्मपत्नीनां कर्दमस्य प्रजापतेः अवतार भगवतः कपिलस्य महात्मनः देवहूत्यां च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षे विनाशनं ध्रुवस्य चरितं पश्चात् पृथुः प्राचीनवर्षिष नारदस्य च संवादस्ततः प्रयोव्रतं द्विजा नाभिस्ततनुचरितमिर्षभस्य भरतस्य च दीपवर्ष समुद्रानगिरि नदीपवर्णं ज्योतिचक्रसंस्थानं पाताल नरकस्थितिः दक्षे जन्म प्रचेतोभ्यस्तत्पुत्राणां च सन्ततिः यतो देवसुरा नरातिर्य नगा खगादय त्वष्टस्य जन्म निधनं पुत्रयस्तद्वितीर्द्विजः दैतेश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावतारस्य विष्णोः शिरादय कौर्मं धान्वन्तरं मास्यं वामनं च जगत्पतेः क्षीरोदमथनं तदमृतार्थे दिवोकसां देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंशः सुदुम्नस्य महात्मनः इलोपाख्यानमत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं ससाद्याद्या निर्गादय शोकन्यं चातसर्यातेः ककुस्थस्य स धीमतः खडवाङ्गस्य च मान्धातुः सौवरेः सगरस्य च रामस्य कौशलेन्द्रस्य चरितं किल्बिषापहं नेमिरङ्गपरित्यागो जनकानां च सम्भव रामस्य भार्गवेन्द्रस्य निच्छत्रः कर्णभुव एलस्य सोमवंशस्य ययातिर्नौस्य च नौस्य च दोषन्तर्भरतस्यापि सन्तनोतस्युतस्य च ययातिर्ज्येष्ठपुत्रस्य यदुर्वंशोऽनुकीर्तितः यत्रावतीर्ण भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माण्य पाराणि कीर्तितान्यसुरदिशः पूतना क्षुपय पानं स्वकटोच्चाटनं शिशो तृणावर्तस्य निष्पेष तथैव बकवशयोः तेनोकस्य सह भ्रातुः प्रलम्बस्य संशय
गोपानां च परित्राणं दाभाग्नेः परिसर्पतः दमनं कालियास्याहेर्माहेर्नन्दमोक्षणं व्रतचर्या तु कन्यानां यत्र तुष्टो च्युतो व्रते प्रसादो यज्ञपत्नीभ्यो विप्राणां सानुतापनं गोवर्धनं धारणं च शक्रस्य सुरवेरथ यज्ञाभिषेकं कृष्णस्य त्रिभिः क्रीडास रात्रिषु शङ्खचूडस्य दुर्बुद्धिर्वधुरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयो व्रजस्त्रीणां विलापश्च मथुरालोकनं तथा गजमुष्टिकचारुढ कंसदीनां च यो व्यधः मृतस्य शयनं सुनो पुनः सन्दीपनिर्गुरो मथुरायं निवसता यदुचक्रस्य यत्प्रियं कृतमुदमरामाभ्यां युतेन हरिणाद्विजा जरासन्धसमानीतः सैन्यस्य बहुशोभत हातघातनमेव नरेन्द्रस्य कुशस्थल्यानिवेशनम् आदानं पारिजातस्य सुधर्माय सुरालयात् रुक्मिण्याहरणं युद्धे प्रमथ्य 200 हरे हरस्य जिह्मणं युद्धे बाणस्य भुजकृन्तनं प्राग्ज्योतिसम्पत्ति महत्त्व कन्यानां हरणं च यत् चैदपुण्डकशाल्वानं दन्तवक्रस्य दुर्मते सम्बरो द्विविधः पीठो मुरा पञ्चाजनादय माहात्यं च वसस्ते सम्भारणशास्त्रदानं भारवतरणं भूमे निमित्तीकृत पाण्डवान् विप्रशापपदेशेन समारस्य कुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुत यत्रात्मविद्याखिला प्रोक्तधरणविणय तत्मर्ते परित्याग आत्मयोगानुभावत युगलक्षणवृत्ते सकलो निर्णामुपप्लव चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागस्य राजर्विष्णुरातस्य धीमत शाखा प्रणयरमिर्षैर्मार्कण्डेयस्य सत्कथा महापुरुषविन्यासः सूर्यस्य जगदात्मन इति चोक्तं द्विजाश्रेष्ठाय पृष्ठोऽहमिहास्मि वा लीलावतारकर्माणि कीर्तितानि सर्वश पले पतितः खलितः चार्तः छुत्वा विवस्व ब्रुवन् हरये नम इत्युच्चैर्मुच्यते सर्वपाकात् पातकात् संकीर्त्यमानो भगवान् अनन्त श्रुतानुभावो व्यसनमि पुंसां प्रविश्य चित्तं विधिनोति शेषं तथा तमर्को भ्रमिवाति वाता भ्रमिवातिवातः मृषागिरस्ताय सतिरसत्कथा न कथ्यते यद्भगवान् दुःखज तदेव सत्यं तदेव मङ्गलं तदेव पुण्यं भगवान् गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव सत्सन्महसो महोत्सवं तदेव स्वकारणवशोषणं नृणां यदुत्तमश्लोकयशो नुगीयते न तद्वचच्चित्रपदं हरेरेयशो जगत्पवित्रं प्रगृणीत करिचित् तद्वाञ्छितीर्थं न तु हंससेवितं यत्राच्युतो तत्र हि साधवो मला सभाग्विसर्गो जनतागसम्प्लवो यस्मिन् प्रतिश्लोकमबद्धिबद्धेऽपि न मन्यन्नन्तस्य शङ्कितानि यः शृण्वन्ति गायन्ति गृह्णन्ति साधव निष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः सत्सुधभद्रमीश्वरेण अर्पितं कर्म यद्यपि नुतमं यशः श्रियामेव परिश्रमः परो वर्णाश्रमाचार तप श्रुतादिषु अविस्मृति श्रीधर पद्मयोर्गुणानुवाद श्रवणादिभिर्हरे अविस्मृति कृष्णपदारविन्दयो चिणोति भद्राणि समं तनोति च सत्तस्य शुद्धिं परमात्म भक्तिं ज्ञानं च विज्ञानविराजयुक्तं यूयं द्विजाग्राभत भूरिभागाय सस्यदात्मनिखिलातं नारायणं देवमदेवमीशम् असहस्रभावजता विवेश अहं च सस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षिभक्त्रात् प्रायोपवेशे निरपते परीक्षितः सदस्य शृणां महतां स शृणताम् एतद्वा कथं विप्रः कथनीयोरुकर्मणः महात्म्यं वासुदेवस्य सर्वशुभविनाशनं या एवं श्रावयन् नित्यं यामक्षणमनन्यतिः सर्दवानुयोनु शृणुयात् पुनत्यात्मानमेव सः द्वादश्यामेकदश्यां वा शृणु वायुष्यवान् भवेत् पठन्त्यनश्नन् प्रयततस्तु भवति पातकी पुष्करे मथुरायां च द्वारावत्यां यथात्मवान् उपस्य समितामेतां पठितमुच्यते भयात् देवता मुनयः सिद्धा पितरो मनवो नृपः यच्छन्ति कामन् गृह्णन्तः शृणोते स कीर्तनात् ऋचोयजं सामानि दिजोदित्यानुविन्दते मधुकुल्याधृतकुल्यापया कुल्या च तत्फलं पुराणम् संहिता मेतामदित्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रोदित्याप्नुयात् संज्ञा राजन्योदति मेखलां वैश्वनिधि पतितं च शूद्रः शुद्धेत पातकात् कलिमलसमतिकालनोखिलेशो हरितरत्र न गीयते यभिगीयते यवीक्ष्णं यह तु पुनर्भगवान् शेषमूर्ति परिपठितोऽनुपदं कथा प्रसङ्गै
तमहमजमनन्तमात्मतत्त्वं जगद्द्वयस्थिति संयमात्मशक्तिं द्युपतिभिरज शक्र शङ्कराद्यैर्दूरवसितस्तवमच्युतं नतोऽस्मि उपचितनवशक्तिभिः सो आत्मा नेपरचितस्थिरजङ्गमालयाय भगवतोपलब्धिमात्रधाम्ने सुररिषभाय नमः सनातनाय सुसुखनिवृतचेतस्भ्युदस्तन्ने भावोऽप्यचितरुचिरलीला कृष्टसारस्तुधियं व्यतनुतकृपयास्तत्त्वदीपं पुराणं तमखिलवृजिनग्नं व्याससूनुं नतोऽस्मि तमखिलवृजिनग्नं व्याससूनुं नतोऽस्मि। ओम श्री श्रीमद्भागवते महापुराणे परमहंसाय सहितायां द्वादशस्कन्धे द्वादशकन्धार्थनिरूपणं नाम द्वादशो पुष्पक श्रीकृष्णार्पणमस्तु। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। अतः त्रयोदशो पुष्पक सुतवाचायं ब्रह्मवर्णेन्द्रुद्रमर्थः स्तुवन्ति दिवे स्तवेर वेदैः साङ्गपदाकरं पणिसैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति योगिनो यस्यं तन्नः विदुषिरस्रगणा देवाय तस्मै नमः। पृष्ठे भ्रामदमन्दरमन्दरगिरिग्राभाग्रकण्डूयनन् निन्द्रालोकमठार्कीर्तिर्भगवतः स्वसा नीलापान्तुवा यत्संस्कारकलानुवर्तनवसा बेलानिभिन्नम्बसां यातायातमतन्द्रितं जलनिधेर्नाद्यापि विश्राम्यति पुराणसङ्ख्यासम्भूतिमस्य वाच्ये वाच्ये प्रयोजने दानं दानस्य माहात्म्यं पाठदेशनिबोधत ब्रह्मं दशसहस्राणि पाद्यं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंशतिर्विंशतिशैवकं दशाष्टो श्रीमद्भागवतं नारदं पञ्चविंशतिः मार्कण्ड्यं नववाहनं च दश पञ्चचतुश्शतं चतुर्दश भविष्यं स्यात् तथा पञ्चाशतानि च दशाष्टो ब्रह्मवैवर्तं लिङ्गमेकादशैवतुः चतुर्विंशतिवाराहमेकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दशकीर्तितं कौर्मं सप्तदशाख्यातं मात्स्यं ततुः चतुर्दश एकोनविंशत्सोपणं ब्राह्मणं द्वादशैवतुः एवं पुराणः सन्दोहः चतुर्लक्ष उदाहरितः तत्राष्टदशसहस्रं श्रीमद्भागवतमिष्यते इदं भगवता प्रुवं न ब्राह्मणेनाय पङ्कजे स्थिताय भविताय कारुण्ये सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्यज्ञानसंयुक्तं हरिलीलाकथा भ्रातामृतानन्दिततत्सुरं सर्ववेदान्तसारं यत् ब्रह्ममैकत्यलक्षणं वस्तु द्वितीयं तन्निष्ठं कैवल्यके प्रयोजनं पोष्टपद्यं पूर्णमास्यां हेमसिंहसमन्वितं ददाति यो भगवन्तं स याति परमं गतिं राजन्ते यावदन्यानि पुराणानि शतं गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीमद्भागवतमिष्यते तद्रसामृततृप्तस्य नान्यत्र स्याद्रति क्वचित् निम्नगानं तथा गङ्गादेवानामच्युतो यथा वैष्णवानां तथा शम्भुपुराणानामिदं तथा क्षेत्राणां चैव सर्वेषां ह्यतकाशी ह्यनुत्तमा तथा पुराणव्रतानां श्रीमद्भागवतं द्विजा श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारण परो भक्त्या विमुच्य नरः कस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनाय कृष्णाय तद्रूपेण योगीन्द्राय तदात्मनाथ भगवान् द्राताय कारुण्यतस् तत्शुद्धं विमलं विश्वकममृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे य इदं कृपया कस्मै व्याचचक्षे मम छवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्पदष्टमो विष्णुरातं ममोचत् भव यथा भक्तिपादयस्तव जायते तथा कुरुष देवेश नाथस्तं न यथा प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणाम दुःखशमनस्तं नमामि हरिं परं प्रणाम दुःखशमनं तं नमामि हरिं परम्। ओम श्री श्रीमद्भागवते महापुराणे वैश्यासिक्याम् अष्टादशसहस्रायां पारमहंसायां सहितायां द्वादशस्कन्धे त्रयोदशो पुष्पकः श्रीकृष्णार्पणमस्तु। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्री कृष्ण चंद्र भगवान की जय। श्रीमद् भागवत महापुराण की जय। जय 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 श्री राधे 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 गोविंद गोविंद राधे। हाम्रा जमारा त
यस्ता भएका नि कलशका जमरा यताका जमरा आज सबै निकालेर एकैचोटि टाउकोमा लाउनु पर्ने छ भर्खर आज भयो टिका लाउने दिन कसैलाई लगाइदिन पनि पाइएन राधे राधे हजुरहरूलाई यसैबाट भगवानको प्रसादी ग्रहण गर्नु है जमरा जय जय श्री राधे।